कदम्बवनचारिणीं मुनिकदम्बकादम्बिनीं निदम्बजितभूतरां सुरनिदम्बिनी सेवितां नवाम्बुरलोचनामभिनवाम्बुदश्यामलां त्रिलोचनकुडुम्बिनीं त्रिपुरसुन्दरीमाश्रये कदम्बवनवासिनीं कनकवल्लकीधारिणीं महार्हमणिहारिणीं मुखसमुल्लसद्वारुणीं दयाविभवकारिणीं दिशतलोचनीं चारिणीं त्रिलोचनकुडुम्बिनीं त्रिपुरसुन्दरीमाश्रये कदम्बवनशालया कुजभरोल्लसन्मालया कुजोपमिदशैलया गुरुकृपालसद्वेलया मदारुणकपोलया मधुरगीतवाचालया कयाभिघननीलया कवचिदावयं लीलया कदम्बवनमध्यकां कनकमण्डलोपस्थितां षडम्बुरुहवासिनीं सततसिद्धसौदामिनीं विडम्बितजपारुचिं विकचचन्द्रचूडामणिं त्रिलोचनकुडुम्बिनीं त्रिपुरसुन्दरीमाश्रये कुचाञ्चितविपञ्चिकां कुटिलकुण्डलालङ्कृतां कुशेशयनिवासिनीं कुटिलचित्तविद्वेषिणीं मदारुणविलोचनां मनसि चारिसम्मोहिनीं मदङ्गमुनिकन्यकां मधुरभाषिणीमाश्रये स्मरप्रथमपुष्पिणीं रुधिरबिन्दुनीलाम्बरां गृहीतमधुपात्रिकां मथविकूर्णनेत्राञ्जलां घनस्तनभरोन्नतां गलितचूलिकां श्यामलां त्रिलोचनकुडुम्बिनीं त्रिपुरसुन्दरीमाश्रये सकुङ्कुमविलेपनामलकचुम्बिकस्तूरिकां समन्दहसितेक्षणां सशरचापपाशाङ्कुशाम् अशेषजनमोहिनीमरुणमाल्यं भूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मराम्यम्बिकां पुरन्धरपुरन्ध्रिकां चिकुरबन्धसैरन्ध्रिकां पितामहपतिव्रतां पुटपडीलचर्चारतां मुकुन्दरमणिमणिलसदलङ्क्रियाकारिणीं भजामि भुवनाम्बिकां सुरवधूडिका चेडिकाम् इति श्रीमत् शङ्कराचार्यविरचितं त्रिपुरसुन्दर्यष्टकं समाप्तम्।